हविः प्रत्यधिदेवता। देवमाता सुरेशाना वेदगर्भाम्बिका धृतिः। सङ्ख्या जातिक्रिया शक्तिः प्रकृतिर्मोहिनी मही। यज्ञविद्या महाविद्या गुह्यविद्या विभावरी। ज्योतिष्मती महामाता सर्वमन्त्रफलप्रदा। दारिद्र्यध्वंसिनी देवी हृदयग्रन्थिभेदिनी। सहस्रादित्यसङ्काशा चन्द्रिका चन्द्ररूपिणी। अकारादिक्षकारान्ता मातृका सप्तमातृका। गायत्री सोमसम्भूतिः सावित्री प्रणवात्मिका। शाङ्करी वैष्णवी ब्राह्मी सर्वदेव नमस्कृता। सैव दुर्गा कुबेराक्षी करवीरनिवासिनी। जया च विजया चैव जयन्ती चापराजिता। कुब्जिका कालिका शस्त्री वीणा पुस्तकधारिणी। सर्वज्ञशक्तिः श्रीशक्तिः ब्रह्म विष्णु शिवात्मिका। इडा पिङ्गलिका मध्ये मृणाली तन्तुरूपिणी। यज्ञेशानी प्रथा दीक्षा दक्षिणा सर्वमोहिनी। अष्टाङ्गयोगिनी देवी निर्बीजध्यानगोचरा। सर्वतीर्थस्थिता शुद्धा सर्वपर्वतवासिनी। वेदशास्त्रप्रमादेवी षडङ्गादिपदक्रमा। शिवा धात्री शुभानन्दा यज्ञकर्मस्वरूपिणी। प्रतिनिमेन का देवी ब्रह्माणि ब्रह्मचारिणी। एकाक्षरा परातारा भवबन्धविनाशिनी। विश्वम्भरा धराधारा निराधाराधिकस्वरा। राका कुहूरमावास्या पूर्णिमानुमतिद्युतिः। सिनीवाली शिववश्या वैश्वदेवी पिशङ्गिला। पिप्पला च विशालाक्षी रक्षोऽग्निवृष्टिकारिणी। दुष्टविद्राविणी देवी सर्वोपद्रवनाशिनी। शारदा शरसन्धात्री सर्वशस्त्रस्वरूपिणी। युद्धमध्यस्थिता देवी सर्वभूतप्रभञ्जनी। अयुद्धायुद्धरूपा च देवी शान्तस्वरूपिणी। गङ्गा सरस्वती वेणी यमुना नर्मदा।